अथ श्रीसुब्रह्मण्यमङ्गलस्तोत्रम्। मङ्गलं देवदेवाय राजराजाय मङ्गलम्, मङ्गलं नाथनाथाय कालकालाय मङ्गलम्, मङ्गलं कार्तिकेयाय गङ्गापुत्राय मङ्गलम्, मङ्गलं जिष्णुजेशाय वल्लीनाथाय मङ्गलम्, मङ्गलं शम्भुपुत्राय जयन्तीसाय मङ्गलम्, मङ्गलं सुकुमाराय सुब्रह्मण्याय मङ्गलम्, मङ्गलं तारकजिते गणनाथाय मङ्गलम्, मङ्गलं शक्तिहस्ताय वह्निजाताय मङ्गलम्, मङ्गलं बाहुलेयाय महासेनाय मङ्गलम्, मङ्गलं स्वामिनाथाय मङ्गलं सरजन्मने, अष्टनेत्रपुरीशाय षण्मुखायास्तु मङ्गलम्, कमलासनवागीश वरदायास्तु मङ्गलम्, श्रीगौरीगर्भजाताय श्रीकण्ठतनयाय मङ्गलम्, श्रीकान्तभागिनेयाय श्रीमत्स्कन्दाय मङ्गलम्, श्रीवल्लीरमणायात श्रीकुमाराय मङ्गलम्, श्रीदेवसेनकान्ताय श्रीविशाखाय मङ्गलम्, मङ्गलं पुण्यरूपाय पुण्यश्लोकाय मङ्गलम्, मङ्गलं पुण्ययशसे मङ्गलं पुण्यतेजसे। इति श्रीसुब्रह्मण्यमङ्गलस्तोत्रं सम्पूर्णम्।